वसोः पवित्रमति शतधारं वसोः पवित्रमति सहस्रधारं मा देवत्वा सविता पुनातु वसोः पवित्रेण शतधारेण सुत्वा कामदुक्षः ॐ शं शनैश्चराय नमः। ॐ शं शनैश्चराय नमः। शुद्धोदकस्नानं समर्पयामि। गर्भोदकस्नानं हिरण्यगर्भः समवर्तताग्रे तस्य त्वष्टा विदुतोपमेति तन्नर्कस्वजातामग्रे ॐ शं शनैश्चराय नमः। गर्भोदकस्नानं समर्पयामि। गर्भोदकस्नानान्तरेण शुद्धोदकस्नानं निकामे निकामे नः पर्जन्यपरिकतुफलवत्यो न ओकदयः पच्यन्तां योगक्षेमो नः कल्प